अथ श्री दुर्गा सप्तशती द्वितीयोऽध्यायः विनियोगः। मध्यमचरितरस्य विष्णुर्ऋषिः महालक्ष्मीर्देवता उष्णिक्छन्दः शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदः स्वरूपम् श्रीमहालक्ष्मी प्रीत्यर्थं मध्यमचरित्रजपे विनियोगः। अथ ध्यानम्। अक्षस्रकपरशुङ्गदेषु कुलिशं पद्मं धनुष्यकुण्डिकां दण्डं शक्तिमसिञ्च चर्मजलजं घण्टां सुराभाजनम् शूलं पाशसुदर्शने च दधति हस्तैः प्रसन्नाननां सेवे सैरिव वरदिनीमिह महालक्ष्मीं सरोजस्थिताम्। अक्षस्रकपरशुङ्गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिञ्च चर्मजलजं घण्टां सुराभाजनम् शूलं पाशसुदर्शने च दधतिं हस्तैः प्रसन्नाननाम् सेवे सैरिव वर्धिनीमिह महालक्ष्मीं सरोजस्थिताम्। ह्रीं ऋषिरुवाच देवासुरमभूद् युद्धं पूर्णमब्धशतं पुरा देवासुरामभूद्युद्धं पूर्वमब्धशतं पुरा महिषे सुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितम् तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितम् जित्वा च सकलान् देवानिन्द्रभून्महिषासुरः जित्वा च सकलान् देवानिन्द्रभून्महिषासुरः ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथावृत्तं तयोस्तद्वन्महिषासुरचेष्टितम् यथावृत्तं तयस्तद्वन्महिषासुरचेष्टितम् यथावृत्तं तयोस्तद्वन्महिषासुरचेष्टितम् त्रिदशाः कथयामासुर्देवाभिभवविस्तरम्
त्रिदशः कथयामासुर् देवाभिभव विस्तरम् सूर्येन्द्राज्ञा नीलेन्दूनां यमस्य वरुणस्य च सूर्येन्द्राज्ञा नीलेन्दूनां यमस्य वरुणस्य च सूर्येन्द्राज्ञा नीलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारांस स्वया यमेवाधितिष्ठति अन्येषां चाधिकारांस स्वया यमेवाधितिष्ठति स्वर्गान्निराकृताः सर्वे तेना देवा गणा भुवि विचरन्ते यथा मर्त्या महिषेण दुरात्मना विचरन्ते यथा मर्त्या महिषेण दुरात्मना एतद्वः कथितं सर्वमरारिविचेष्टितम् एतद्वः कथितं सर्वमरारिविचेष्टितम् सर्वमरारिविचेष्टितम् ममरारिविचेष्टितं शरणं वः प्रपन्नः स्म वधस्तस्य विचिन्त्यताम् एतद्वः कथितं सर्वमरारिविचेष्टितं शरणं वः प्रपन्नाः स्म वधस्तस्य विचिन्त्यताम् एत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटीकुटिलाननौ चकारं कोपं शम्भुश्च भ्रुकुटीकुटिलाननौ ततोतिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राममहत्तेज ब्रह्मणः शङ्करस्य च निश्चक्राममहत्तेज ब्रह्मणः शङ्करस्य च ततोतिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत निर्गतं सुमहत्तेजस् तच्चैक्यं समगच्छत अन्येषां
चैव देवानां शर्क्रादीनां शरीरतः निर्गतं स्वमहत् तेजस् तैक्यैक्यं समगच्छत अतीव तेजसः कूटं ज्वलन्तामिव पर्वतम् अतीव तेजसः कूटं ज्वलन्तामिव पर्वतम् ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वादेवा शरीरजम् एकस्थं तदा भून्नारी व्याप्तलोकत्रयं त्विषा यद्भूच्छाम्भवं तेजस्तेन जायत तन्मुखम् यां येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मम् मध्यं चैन्द्रेण चाभवत् सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत् वारुणेन च जङ्घोरु नितम्भस्तेजसा भुवः वारुणेन च जङ्घोरु नितम्भस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनां च कराङ्गुल्यः कौवेरेण च नासिका तस्यास्तु दन्तः सम्भूतः प्राजापत्येन तेजसा नयनात्रितायं जज्ञे तथा पावका तेजसा तस्यास्तु दन्तः सम्भूतः प्राजापत्येन तेजसा नयनात्रितायं यज्ञे तथा पावक तेजसा भ्रुवौ च सन्धयोस्तेजः श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसा शिवा भ्रुवौ च सन्धयोस्तेजः श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसा शिवा ततः समस्तदेवानां तेजोराशि समुद्भवाम्
तां विलोक्यमोदं प्रापुरमरमहिषार्दितः तां विलोक्यमोदं प्रापुरमरमहिषार्दितः शूलं शूलाद्भिनिष्कृष्य ददौ तस्यै पिनाकधृक् शूलं शूलाद्भिनिष्कृष्य ददौ तस्यै पिनाकधृक् ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शूलं शूलाद्भिनिष्कृष्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधी वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्ष घण्टामैरावतद्गजात् वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात् कालदण्डादियमोदण्डं पाशं चाम्बुपतिर्ददौ कालदण्डाद्यमोदण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुं समस्तरोमकूपेषु निजरश्मिन्न दिवाकरः समस्तरोमकूपेषु निजरश्मिन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलम् समस्तरोमकूपेषु निजरश्मिन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलम् क्षीरोदक्षामलं हार मजरे च तथाम्बरे क्षीरोदश्चामलं हार मजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च
अर्धचन्द्रं तथा शुभ्रम् केयूरान् सर्वबाहुषु नो पुरौ विमलौ तद्वद्ग्रैवेयकममुत्तमं ग्रैवेयकमनुत्तमं नो पुरौ विमलौ तद्वद्ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वाङ्गिलेषु च करत्नानि समस्ता स्वाङ्गिलेषु च समस्तास्वाङ्गुलीषु च समस्तास्वाङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अम्लान् पङ्कजं मालां शिरस्योरसि चापराम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अम्लान् पङ्कजं मालां शिरस्योरसि चापराम् अदज्जलधिस्तस्यै पङ्कजं चाति शोभनम् अदज्जलधिस्तस्यै पङ्कजं चाति शोभनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददाव शून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितं नागहारं ददौ तस्यै धत्ते यः पृथिवीमिमाम् नागहारं ददौ तस्यै धत्ते यः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चैः साट्टहासं मुहुर्मुहुः सम्मानिता ननादोच्चैः सम्मानिता ननादोच्चैः साट्टहासं मुहुर्मुहुः तस्या नादेन घोरेण कृष्णमापोधितं नभः
तस्यानादेन घोरेण कृष्ण कृष्ण मापुरितं नवः सम्मानिताननादोच्चैः साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृष्णमापोरितं नवः अमायता ते महता प्रतिशब्दमहान्भूत् अमायताति महता प्रतिशब्दमहान्नभूत् अमायताति महता प्रतिशब्दमहान्नभूत् चुक्षुवोः सकलालोकाः समुद्राश्च चकम्पिरे चुक्षुवोः सकलालोकाः समुद्राश्च चकम्पिरे चचालवसुधा चेलुः सकलाश्च महेधरः जायेते देवाश्च मुदा तामूचुः सिंहवाहिनीम् जायेते देवाश्च मुदा तामूचुः सिंहवाहिनीम् मुनयश्चैनं भक्तेनम्रात्ममूर्तयः तुष्टुर्मुनयश्चैनं मुनयश्चैनं भक्तेनम्रात्ममूर्तयः दृष्ट्वा समस्तम् संक्षुब्धं त्रैलोक्यममरारयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते सन्नद्धाखिलसैन्यास्ते समुत्तस्थोरुधायुधः समुत्तस्थोरुधायुधः सन्नद्धाखिलसैन्यास्ते समुत्तस्थोरुधायुधः आह किमेतदिति क्रोधा दभास्य महिषासुरः आह किमेतदिति क्रोधा दभास्य महिषासुरः क्रोधा भाष्य महिषासुरः आह किमेतदिति क्रोधादभाष्य महिषासुरः अभ्याधावत तं शब्दमशेषैरसुरैर्वृतः अभ्याधावत तं शब्दमशेषैरसुरैर्वृतः सदा दर्शतत देवीं व्याप्तलोकात्रयं त्विषा सदा दर्श तत देवीं व्याप्तलोकात्रयं त्विषा पादक्रान्त्या नता भुवं
क्षोभिताय शेषपातालं धनुर्ज्ञानिः स्ववनेन तं पादाक्रान्त्या भुवं किरीटोल्लिखिताम्बरां क्षोभिताशेषपातालां धनुर्ज्ञानिः स्ववनेन ताम् दिशो भुजा सहस्रेण समन्ताद्व्याप्य संस्थिताम् दिशो भुजा सहस्रेण समन्ताद्व्याप्य संस्थिताम् ततः प्रववृते युद्धम् तया देव्या सुरद्विषाम् ततः प्रववृते युद्धं तया देव्या सुरद्विषाम् शस्त्रास्त्रैर्बहुधा मुक्तैरादीपिता दिगन्तरम् शस्त्रास्त्रैर्बहुधा मुक्तैरादीपिता दिगन्तरं महिषासुरासेनानीश्चिक्षराख्यमहिषा महिषासुरसेनानीश्चिक्ष राख्युमहासुरः शस्त्रास्त्रैर्बहुधा मुक्तैरादीपितदिगन्तरम् महिषासुरासेनानीश्चिक्षराख्यो महासुरः युयुधे चामरश्चान्यैश्चतुरङ्गावलान्वितः युयुधे चामरश्चान्यैश्चतुरङ्गावलान्वितः बलान्वितः रथानामयुतैः षड्भिः रुद्राख्यमहासुरः षड्भिरुदग्राख्यमहासुरः युयुधे चामरश्चान्यैश्चतुराङ्गावलान्वितः रथानामयुतैः षड्भिः रुद्राख्यमहासुरः षड्भिरुदग्राख्यमहासुरः षड्भिरुदग्राख्यो महासुरः अयोध्या तायुतानां च सहस्रेण महाहनुः अयोध्यातायुतानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुतैः रसीलोमा महासुरः पञ्चाशद्भिश्च नियुतैः
रसीलोमा महासुराः आयुतानां शतैः षड्भिर्वाष्कलो युयुधे रणे गजावाजिसहस्रौघैरनेकैः परिवारिताः आयुतानां शतैः षड्भिर्वाष्कलो युयुधे रणे गजवाजी सहस्रौघैरनेकैः परिवारिताः वृतरथानां कोटया च युद्धे तस्मिन्नयुध्यता वृतरथानां कोटया च युद्धे तस्मिन्नयुध्यता बिडालाख्योयुतानां च पञ्चाशद्भिरथायुतैः बिडालाख्योयुतानां च पञ्चाशद्भिरथायुतैः युयुधे संयुगे तत्र रथानां परिवारिताः युयुधे संयुगे तत्र रथानां परिवारिताः अन्ये च तत्रायुतशो रथनागाहयैर्वृताः अन्ये च तत्रायुतशो रथनागाहयैर्वृताः युयुधुः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तरथानां दन्तिनां तथा युयुधुः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तरथानां दन्तिनां तथा हयानां च वृतयुद्धे तत्राम्भोन्महिषासुराः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधुः संयुगे देव्या खड्गैः पारशुपट्टिशैः युयुधुः संयुगे देव्या खड्गैः पारशुपट्टिशैः केचिच्चाचक्षुपोः शक्तिः केचित् पाशांस्तथा परे केचिच्चाचक्षुपोः शक्तिः केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु ते तं हन्तं प्रचक्रमुः देवीं खड्गप्रहारैस्तु ते तं हन्तं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका देवीं खड्गप्रहारैस्तु ते तं हन्तं प्रचक्रमुः
सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलायैवा प्रतिच्छेदा निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरा देहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धधुतासटो देव्यावाहनकेसरी सोऽपि क्रुद्धधुतासटो देव्यावाहनकेसरी चचारासुरासैन्येषु वनेष्विवाहुताशनः चचारासुरासैन्येषु वनेष्विवाहुताशनः निःश्वासान्मुमुचेयांश्च युध्यमाना रणिम्बिका निःश्वासान्मुमुचेयांश्च युध्यमाना रणिम्बिका त एव सद्यः सम्भूता गणाः शतसहस्रशः युयुधुस्ते परशुभिर्भिन्दिपालास्यपट्टिशैः युयुधुस्ते परशुभिर्भिन्दिपालास्यपट्टिशैः नाशयन्त सुरागणान् देवी शक्त्योपबृंहिताः नाशयन्तो सुरागणान् देवी शक्त्योपबृंहिताः अवादयन्ता पटहान् गणाः शङ्खास्तथा परे नाशयन्तोऽसुरागणान् देवी शक्त्योपबृंहिताः ब्रह्मिता देवी शक्त्योपबृंहिता अवादयन्ता पटहान् गणाः शङ्खास्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजाघान् महासुरान् पातयामास चैवान्यान् घण्टास्वावनविमोहितान्
खड्गादिभिश्च शतशो निजघान् महिषासुरान् पातयामास चैवान्यान् घण्टास्वनविमोहितान् असुरान् भुवि पाशेन वध्वाच्चान्यान् कर्षयत् असुरान् भुवि पाशेन वध्वाच्चान्यान् कर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोथिता निपातेन गदया भुवि शेरते वेमुश्च केचिद् रुधिरं मुसलेनावृषंहतः केचिन्निपातिता भूमौ भिन्नाः शूलेन वक्षसि निरन्तराः शरौघेन कृताः केचित् रणाजिरे निरन्तराः शरौघेन कृताः केचित् रणाजिरे श्येनानुकारिणः प्राणान् मुमुचुस्त्रे दशार्दनः श्येनानुकारिणः प्राणान् मुमुचुस्त्रे दशार्दनः केषाञ्चित् बाहवश्चिन्ना ग्रीवा तथा परे केषाञ्चित् बाहवश्चिन्ना नाश्चिन्ना ग्रीवास्तथा परे शिरांसि पेतुरन्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुर्व्यर्महासुरः शिरांसि पेतुरन्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे महासुरः एकवाहवक्षचरणः केचिद्देव्याद्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः एकवाहवक्षचरणः केचिद्देव्याद्विधा कृताः छिन्नेऽपि चान्यशिरसि पतिताः पुनरुत्थिताः कबन्धायुधुर्देव्या गृहीता परमायुधः नन्दृतोश्चापरे तत्र युद्धेतुर्यलाश्रितः युद्धेतुर्यलयाश्रितः यलयाश्रितः नन्दृतश्चापरे तत्र
युद्धेतुर्यलयाश्रितः यलयाश्रितः कबन्धाश्चिन्नशिरसः कबन्धाश्चिन्नशिरसः खड्गशक्त्यष्टिपाणयः खड्गशक्त्यष्टिपाणयः तिष्ठेति भाषन्त देवी मन्ये महासुराः पातितैरथनागाश्वैरसुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्र भूत्स महारणः अगम्या सा भवत्तत्र यत्र भूत्स महारणः शोणितौघमहानद्यः सदयस्तत्र प्रसुर्वुः सदयस्तत्र प्रसुर्वुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनाम् क्षणेन तन्महासैन्यमसुराणां तताम्बिका निन्ये क्षयं यथा निस्तृणदारुमहाचयम् शोणितौघमहानद्यः सद्यस्तत्र प्रसुर्वुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यमसुराणां तताम्बिका निन्ये क्षयं यथा निस्तृणदारो महाचयं स च सिंहमहानादमुत्सृज्यन्तधुतकेसरः स च सिंहमहानादमुत्सृज्यन्तधुतकेसरः शरीरेभ्यमरारीणा मसूनिवा विचिन्वती शरीरेभ्यमरारीणा मसूनिवा विचिन्वती देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः यथैषां तुतुशुर्देवः पुष्पवृष्टिमुच दिवि यथैषां तुतुशुर्देवः पुष्पवृष्टिमुच दिवि जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये द्वितीय जगदम्बा चरणकमलेभ्यो अर्पणमस्तु। श्रीराजराजेश्वरी भगवतये जयतु।